किं भवन्तः सर् चार्ल्स् विल्किन्स् इत्याख्यं पुरुषं जानन्ति? सः ऐदम्प्राथम्येन भगवद्गीताग्रन्थम् आङ्ग्लभाषया अनूदितवान्। सः कदा एतत् कार्यं कृतवान् इति जानन्ति वा भवन्तः? एतत् कार्यं तु 18 शतकाब्दे एव साधितम् आसीत्। यदि कश्चन विदेशीयः भारतम् आगत्य वाराणसीं गत्वा संस्कृतम् अधीत्य अनुवादम् अपि कृतवान् चेत् तर्हि वयं भारतीयाः कुतः एतादृशेषु कार्येषु अस्माकं भगवद्गीतायाः पठने अनासक्ताः, संस्कृतस्य अध्ययने अनासक्ताः, न उत्साहवन्तः इति सर्वदा अयं विचारः मम मनः बाधते।